नाम नमस्ते अत्र। मातुः जन्मदिवसः वर्तते, अतः वयं जन्मदिवसमाचरामः। अये तर्हि संस्कृते आचरन्तु। भवतु। हा, प्रारम्भः। प्रार्थयामहे भवशतायुषे, प्रार्थयामहे भवशतायुषे। ईश्वरः सदा त्वां च रक्षतु, ईश्वरः सदा त्वां च रक्षतु। पुण्यकर्मणा कीर्तिमार्जय, पुण्यकर्मणा कीर्तिमार्जय। जीवनं तव भवतु सार्थकं, जीवनं तव भवतु सार्थकं। जन्मदिनमिदम् अयि प्रिया सखे, जन्मदिनमिदम् अयि प्रिया सखे। शन्तनोतु ते सर्वदा मुदं, शन्तनोतु ते सर्वदा मुदं, सर्वदा मुदं, सर्वदा मुदम्। जन्मदिनस्य